राधे कृष्ण। ओम श्री गुरुभ्यो नमः। श्रीमन्नारायणीयम दशकम नंबर 59 वेणुगान वर्णन। ट्यून फर्स्ट 9 श्लोकास कल्यताम 10th श्लोका सान्द्र। त्वत्पूर्णवकलाय कोमलं प्रेमदोगणमशेषमोहनं ब्रह्मतत्त्वपरचिन्मुदात्मकं वीक्ष्य सम्मुहुरन्वहं स्त्रियः मन्मथोन्मदितमानसाः त्वद्विलोकनरतास्ततस्ततः गोपिकास्तवनसेहिरे हरे काननोपगतिमभ्यहर्मुखे निर्गते भवति दत्तदृष्टयः त्वद्गतेन मनसा मृगेक्षणाः वेणुनादमुपकर्ण्य दूरतः त्वद्विलासकदयाभिरेमिरे काननान्तमितवान् भवानपि स्निग्धपादपदले मनोरमे व्यत्ययाकलितपादमास्थितः प्रत्यपूरयत वेणुनालिकां मारबाणदुतकेचरीकुलं निर्विकारपशुपक्षिमण्डलं द्रावणं च दृशतामभिप्रभो तावकं व्यजनि वेणुकूजितं वेणुरन्ध्रतरलाङ्गुलीतलं तालसञ्चलितपादपल्लवं तत्स्थितं तव परोक्षमभ्यहो संविचिन्त्य मुमुहुर्व्रजाङ्गनाः निर्विशङ्गभवदङ्गदर्शिनीः केचरीः खगमृगान् पशूनपि त्वत्पदप्रणयि काननं च ताः धन्यधन्यमिति नन्वमानयन् आपिबेयमदरामृतं कदा वेणुभुक्तरसशेषमेकदा दूरतो बतकृतं दुराशयेति आकुला मुहुरिमा समामुहन् प्रत्यहं च पुनरित्तमङ्गणाः चित्तयोनिजनिता तनुग्रहात् बद्धरागविवशास्त्वयि प्रभो नित्यमापुरिह कृत्य मूढताम् रागस्तावज्जायते हि स्वभावात् मोक्षापायो यत्नतस्यान्न वा स्यात् तासां त्वेगं तत्त्वयं लब्धमासीत् भाग्यं भाग्यं पाहि मारुदेश भाग्यं भाग्यं पाहि मारुदेश भाग्यं भाग्यं पाहि मारुदेश। श्रीहरये नमः, श्रीहरये नमः, श्रीहरये नमः। सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द। राधे कृष्ण।